आमलकी एकादशी निमित्त आवळी दीपदान. श्री पांडुरंगाष्टकम्. महायोगपीठे तटे भीमरथ्यां वरं पुण्डरीकाय धातं मुनीन्द्रें समागत्य नित्यन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं तडिद्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं त्विष्टिकायां समन्मस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं प्रमाणं भवाब्देरिधं मामकानां नितम्बकराभ्यां धृतो येन तस्मात् विधातुर्व्यसत्यैर्धुतो नाभिकोशः परब्रह्मलिङ्गं भजे पाण्डुरङ्गं स्फुरत्कौस्तुभालङ्कृतकण्ठदेशे श्रियाजुष्टकेयूरकं श्रीनिवासं शिवं शान्तपिण्डं वरं लोकपालं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं शरच्चन्द्रबिम्बाननं चारुहासं लसत्कुण्डलाक्रान्तं गुण्डस्थलाङ्गनं जपारागबिम्बाधरं कञ्जनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं किरीटोज्ज्वलत्सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरध्यं त्रिसम्भाकृतिं भर्रमाल्यवतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं विभुवेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवां वृन्दकानन्दनं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् अजं रुक्मिणीप्राणसञ्जीवनं तं परं धाम कैवल्यमेकं तुरीयं प्रसन्ना प्रपन्नहर्ति हरं देवदेव परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् इति श्रीमच्छत्कराचार्य विरचितं पाण्डुरष्टाङ्गस्तोत्रम्।